ओम नमो भगवते वासुदेवाय। ओम श्रीकृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयम् अतं चतुर्थं दशकम् अष्टाङ्गयोगवर्णनं योगसिद्धिवर्णनं च। कल्यता मम कुरुष्व तावतीं कल्यते भवदुपासनय्यया स्पष्टमष्टविधयोगचन्यया पुष्टया तव तुष्टिमाप्नुयाम् ब्रह्मचर्यदृढादिभिर्यमैः प्राप्लवादिनियमैश्च पाविदाः कुर्महे दृढममी सुखासनं पङ्कजात्यमपि वा भवत्पराः तारमन्दरणिचिन्त्यसन्ततं प्राणवायुमभियम्य निर्मलाः इन्द्रियाणि विषयाददाबाहृत्या स्महेम् यास्महे भवतुपासनोन्मुखाः अस्फुटे बभूषिते प्रयत्नतः धारयेम दिशणां मुहुर्मुहुः तेन भक्तिरसमन्त्रतार्द्रताम् उद्वहेम भवदङ्घ्रिचिन्तकाः विस्फुटावयवभेदसुन्दरं त्वद्बभुस्थितिरसुचिरसुशीलनावशात् आश्रमं मनसि चिन्तयामहे ध्यानयोगनिरस्तात्वदाश्रयाः ध्यायतां सकलमूर्तिमीदृशीम् उन्मिषन्मधुरताकृतात्मनां सान्द्रमोदरसरूपमान्तरं ब्रह्मरूपमयि देव भासते तत्समस्वदनरूपिणीं सिद्धिं त्वत्समाधिमयि विश्वनायक आश्रिता पुनरतः परिच्युतौ आरभे मही च धारणातिकम् इत्थमप्यनशनं निर्भरोल्लसत् त्वत्परात्मसुखकल्पितोत्सवाः मुक्तभक्तकुलमौलिताङ्गदाः सञ्चरेम सुखनारदादिवत् त्वत्समाधिविजये तु यः पुनर्मङ्क्षुमोक्षरसिकभ्रमेण वा योगवश्यमनिलं षडाश्रयैरुन्नयद्यज सुषुम्नया शनैः लिङ्गदेहमपि संत्यजन्तः लीयते त्वयि परे निराग्रहः ऊर्ध्वलोककुतुकीतुमूर्धतः सार्धमेव करणे निरीयते अग्निवासरवलक्षपक्षगैः रुत्तरायणजुषुषा च जुषुजुषा च दैवतैः प्रापितोरविपदं भवत्परः मोदवान् ध्रुवपतां तमीयते आस्थितोऽथ महरालययता शेषवक्त्रदहनोष्मणाद्यते हीयते भवदुपाश्रयस्तथा तदा वेदसपदमपुरैव वा तत्र वा तव पदे तवा वसन् प्राकृतप्रलययेति मुक्ततां स्वेच्छया खलु पुरा विमुच्यते संविभिद्य जगदण्डमोजसा तस्य च क्षितिपयो महो निलभ्यो महत्प्रकृति सप्तकावृत्तिः तद्दधात्मकतया विशन् सुखी यादिते पदमनावृतौ विभो अर्चिरादिगतिमेतृषीन् वृजन् विच्युतिं न भजते जगत्पदे सच्चिदात्मक भवद्गुणोदयानुच्चरं तमलिरेशन पाहि माम् अष्टाङ्गयोगवर्णनं योगसिद्धिवर्णनं चेते चतुर्थं दशकं समाप्तम् अतं पंचमं दशकं विराट पुरुषोत्पत्ति प्रकार वर्णनम् व्यक्ता व्यक्तमिदं न किञ्चिदभवत् प्राकृत प्रत्यये माययां पुनसांयुरुद्ध विकृतौ त्वय्यागतायालयं नो मृत्युश्च ददामृतश्च सम्भूर्णान्धो नान्धो न रात्रे स्थितिः तत्रैकस्त्वमशिष्यताखिलपरानन्दप्रकाशात्मना कालकर्मगुणश्च जीवनिवः विश्वञ्च कार्यौ विभो चिल्लीलारदिमेयुषि त्वयि तदा निर्लीनतामाययुः तेषा नैव वदन्त्यसत्त्वमयि भो सत्यात्मना
तिष्ठता नो चेत् किं गगनप्रसूनदृशां भूयो भवेत् सम्भवः एवं च विगता वीक्षांसि सृचात्मिकाम् बिभ्राणे त्वयि सुक्षुभे त्रिभुवनी भावाय माया स्वयं माया खलु कालशक्तिरखिला पृष्ठं स्वभावो विच प्रादुर्भूय गुणान् विकास्य तस्या सहायक्रियाम् माया सन्निहितो प्रविष्ट बभुषा साक्षीदिगीतो भवान् भेदैस्तां प्रतिबिम्बतो विविशिवान् जीवोऽपि नैवापरः कालाधिप्रतिबोधितार्थ भवता संचोदिता च स्वयं माया स खलु बुद्धितत्त्वमसृजन् ज्योऽसौ महानुच्यते तत्रासौ त्रिगुणात्मकोऽपि च महान् सत्त्वप्रधान् स्वयं जीवेऽस्मिन् खलु निर्विकल्पमहिमित् युद्बोधनिष्पादकः चक्रेऽस्मिन् सविकल्पबोधमकमहन् तत्त्वं महान् खल्वसौ सम्पुष्टं त्रिगुणैस्तमोदिबहुलं विष्णो भवत्प्रेरणात् सोऽहं च त्रिगुणक्रमाद्रिविधता आसाप्य वैकारिकः तेजसधामसा विधि भवन्नाप्येन सत्त्वमात्मना देवानीन्द्रियामानिनो कृतं दिशा बाधार्कपाश्य विनः बन्हीनिन्द्रयाच्युतमित्रकान् विदुविधि शारीरकान् भूमन्मानसबुद्ध्यहङ्कृतिमिलक्षिप्ताख्यभृत्यन्वितं तच्चान्दःकरणं विभो तव बलात् सत्त्वांश एवासृजत् जातस्तेजसदो दशेन्द्रियगणास्तत्तामसांशात्मुनः तन्मात्रं नभसो मरुत्पुरपते शब्दो जनित्वद्बलात् शब्दात्मयोम तदस्सज्जितः विभो स्पर्शन्ततो मारुतं तस्मात् रूपमततो महोतचरसं तोयं च गन्धं महीम् एवं माधव पूर्वकलनां दाद्याद्यधर्मान्वितं भूतग्राममिवोध्वमेव भगवन् प्राकाशयस्तामसात् एते भूतगणास्तदेन्द्रियगणा देवाश्च जातः पृथक् नोषे गुर्भुवनाण्डनिर्मित विधौ देवैरमीभिस्तथा सुक्तिभिर्नुतगुणस्तत्त्वान्यमून्यविशन् चेष्टाशक्तिमुदीर्यतानि कडयन् हैरण्यमण्डौ यदा अण्डं तत्खलु पूर्वसृष्टसलिले तिष्ठत्सहस्रं समाह निर्भ्यन्दन्नकृताश्च चतुर्दश जगद्रूपं विराडाद्वयम् साहस्रैः निःशेषजीवात्मकः निर्भातोऽसि मरुत्पुराधिपसमान् त्रायस्व सर्वमयात् इति विराट् पुरुषोत्पत्ति प्रकारवर्णनं नाम पञ्चमं दशकं समाप्तम् अष्टमं दशकं विराट्देहस्य जगदात्मत्मवर्णनम् एवं चतुर्दश जगन्मयताङ्कतस्य पातालमीश तव पादतलं वदन्ति पादोद्भदेशमपि देवरसादलं कुल्भद्वयं खलु महादलमद्भुतात्मन् जङ्घे तलातलमथो सुदलं च जानो युगलौ विदलातले द्वे चोनीतलं जगनमम्बरमङ्गनाभिः
वक्षश्च शक्रनिलयस्तव चक्रपाणे ग्रीवामहस्तव मुखं च जनस्तवस्तु फालं शिरस्तव समस्तमयस्य सत्यम् एवं जगन्मयतनो जगदाश्रितैरभ्यन्यैर्निबद्धबभुषे भगवन् नमस्ते त्वद्ब्रह्मरन्ध्रपदमीश्वर विश्वगन्ध चम्भांसि केशव गणास्तव केशपाशाः पाशाः उल्लासिचिल्युकलं धृहीनस्य गेहं पक्ष्माणि रात्रिदिवसौ सविता च नेत्रे निःशेष विश्वरचना च कटाक्षमोक्षः कर्णो दिशोष्वियुगलं तव नासिके द्वे लोभत्रभे पें च बहवं नधरोत्तरोष्टौ तारागणश्च दशनाशमनश्च दंष्ट्रा मायाविलासहसितं स्वसितं समीरः जिह्वाजलौ वचनमीशमुषकुन्तं पंक्तिः सिद्धादयस्वरगणा मुखरन्ध्रमग्निः देवा भुजस्तनयुगौ सुस्तनयुगं तव धर्म देवः भृष्टन्ध्वधर्म इह देवमनसुधांसुः अव्यक्तमेव हृदयाम्बुजमम्बुजाक्ष कुचिस्समुद्रनिवहा वसनं तु संध्ये शेफः प्रजापतिरसौ वृषणौ च मित्रः श्रोणीस्थलं मृगगणः पदयोर्नखास्ते अस्त्युष्टरसैं तव मुखागमनं तु कालः विप्रादिवर्ण भवनौ वदनाब्ज जबाहुः चारूरुयुग्मचरणं करुणाम्बुधे ते संसार चक्रमयि चक्रधर क्रियास्ते वीर्यं महासुरगणोऽस्ति च कुलानि शैलाः नाट्यसरित् समुदयस्तरवश्चरोम जीयाति तन्तौ वपुरनिर्वचनीयमीश ईदृग्जगन्मय वपुस्तव कर्मभाजा कर्मावसानसमये स्मरणीयमाहुः तस्यान्दरात्मबभुषे विमलात्मनेते वातालयाधिपनमोऽस्तु निरुन्धिरोगान् यशिदेम् अष्टाङ्गं दशकं समाप्तं विराट्देगस्य जगद्वर्णनं नाम अथ सप्तमं दशकं हिरण्यगर्भोत्पत्तिवर्णनं वैकुण्ठदर्शनं च एवं देवचतुर्दशात्मक जगद्रूपेण जातः पुनः तस्योद्भवं खलु सत्यलोकनिलये जातोऽसि धाता स्वयं यं शंसन्ति हिरण्यगर्भमखिल त्रैलोक्यजीवात्मकं यो भूस्फीतरजो विकार विकसन् नानाशिश्रुचारसः सोऽयौ विश्वविसर्गदत्त हृदय सम्भस्यमान स्वयं बोधं खल्वनवाप्य विश्वविषयं चिन्ताकुलस्तस्थिमान् तावत्त्वं जगतां पदे तव तपेत्येवं हि वैहायसीं वाणी मे नमशिश्रवश्रुति सुखां कुर्वं स्तव प्रेरणाम् कोसो मामवद पुमानिधि जलापूर्णे जगन्मण्डले दिक्षोद्भीक्ष्य किमभ्यनीर्चितवदा वाक्यार्थमुत्पश्यता दिव्यं वर्षसहस्रमात्त तपसा तेन त्वामाराधितः राधितः तस्मै दर्शितवानसि स्वनिलयौ वैकुण्ठ मेघाद्भुतम् माया यत्र गदाभिनो विकुरुते बाधे जगद्भ्यो बहिः शोकक्रोध विमोहसाध्वसमुखा भावास्तु दूरं गदा सान्द्राणं दझरी च यत्र परमज्योति
प्रकाशात्मके तत्ते धाम विभावितौ विजयते वैकुण्ठरूपौ विभो यस्मिन्नाम चतुर्भुज हरिमणिः श्यामावतादद्विषग नानाभूषणरत्नदीपितदधीशो दधीशो राजद्विमानालयाः भक्तिप्राप्त तदा तथा विदोन्नतपदा दिव्यन्ति दिव्यजनाः तत्ते धाम निरस्तसर्वशमलौ वैकुण्ठरूपं जयेत् दिव्यवधूजनैरभिवृता विद्युल्लतातुल्यया विश्वोन्मादनहृद्यकात्रलतया विद्योदिदासान्तरा त्वत्पादाम्बुज सौरभैकदुगालक्ष्मी स्वयं लक्ष्यते यस्मिन् विस्मयनीय दिव्य विभवन् तत्ते पदं देहि मे तत्रैवं प्रतिदर्शिते निजपदे रत्नासनाभ्यासितं भास्वत्कोटिरसत्क्रीडकडगाद्या कल्पद्धिप्राकृती श्रीवत्साङ्गितमार्तकौस्तुभमणि छायारुणङ्कारणम् विश्वेशं तव स्वरूपमैक्षत विधिस्तत्ते विभो पादु मे कालाम्भोदकलाय कोमलरुचि चक्रेण चक्रं दिशाम् आवृण्वाणमुदारमन्दहसि तत्स्यन्द प्रसन्नाननम् राजत्कम्बुगदारिपङ्कजधर श्रीमद्भुजामण्डलम् स्रष्टुर्दुष्टिकरौ वपुस्तव विभो मद्रोगमुद्वासये दृष्ट्वा संवृत संभ्रमः कमलभूस्त्वत्पादपादोरुहे हर्षावेशवशं वधो निबदित प्रीत्या कृतार्थी भवन् ज्ञानास्येव मनीषितं मम विभो ज्ञानं तथा पादय द्वैताद्वैत भवत्स्वरूप परमित्याचष्ट तं त्वां भजे आदाम्रे चरणे विनम्रमथ तं हस्तेन हस्ते स्पृशन् बोधस्ते भविता न सर्गविधिभिर्बन्धोऽपि सञ्जायते नित्याभाषकिरं प्रोच्च निधरान् तच्चित्तकूटस्वयं सृष्टौ तं समुदैरयः स भगवन् उल्लासयोल्ला गथा इति श्रीमन्नारायणीये हिरण्यगर्भोत्पत्तिवर्णनं वैकुण्ठदर्शनं चेति शब्दमं दशकं समाप्तं नारायणाखिल गुरु भगवन् नमस्ते नारायणाखिल गुरु भगवन् नमस्ते।